ओम नमः शिवाय। जब मन विचलित हो जाए, भौतिक सुख होते हुए भी भीतर शांति न मिले और जीवन बार बार विघ्नों से घिरा रहे, तो समझ लीजिए कि आपको माँ त्रिपुर सुंदरी की शरण में जाने का संकेत मिल चुका है। माँ त्रिपुर सुंदरी श्री विद्या की अधिष्ठात्री, संपूर्ण ब्रह्मांड की सौंदर्य शक्ति और सिद्धि की अधिपति। उनका यह रक्षा स्तोत्र सिर्फ बाहरी संकटों से नहीं, बल्कि भीतर के भय, भ्रम और रुकावटों से भी रक्षा करता है। यह स्तोत्र केवल एक पाठ नहीं, यह एक दिव्य कवच है जो साधक के जीवन को सौंदर्य, समृद्धि, सुख और सिद्धि से भर देता है। गुप्त नवरात्रि के इस विशेष दिन पर श्रद्धा, मौन और भक्ति से करें इसका श्रवण और माँ त्रिपुर सुंदरी की कृपा का अनुभव करें। अथ श्री त्रिपुर सुंदरी रक्षा स्तोत्रम्। त्रिपुरे त्वं जगन्माता श्रीविद्ये परमेश्वरी, भक्तानां रक्ष च सर्वेभ्यः संकटादपि दुर्गमे। शिववामाङ्कनिलया कामराजाधिदेवता, सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्रे ललिते प्रेमरूपिणी, दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी, सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे, त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा, गूढशत्रुन्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः, सर्वविघ्नहरं देवी त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं, स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः, द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी, मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः, सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। त्रिपुरे त्वं जगन्माता श्रीविद्ये परमेश्वरी, भक्तानां रक्ष च सर्वेभ्यः संकटादपि दुर्गमे। शिववामाङ्कनिलया कामराजाधिदेवता, सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्रे ललिते प्रेमरूपिणी, दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी, सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे, त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा, गूढशत्रुन्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः, सर्वविघ्नहरं देवी त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं, स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः। द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी। मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः। सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। त्रिपुरे त्वं जगन्माता श्रीविद्ये परमेश्वरी। भक्तानां रक्ष च सर्वेभ्यः सङ्कटादपि दुर्गमे। शिववामाङ्कनिलया कामराजाधिदेवता। सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्री ललिते प्रेमरूपिणी। दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी। सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे। त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा। गूढशत्रुन्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः। सर्वविघ्नहरं देवी त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं। स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः। द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी। मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः। सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। त्रिपुरे त्वं जगन्माता श्रीविद्ये परमेश्वरी। भक्तानां रक्ष च सर्वेभ्यः सङ्कटादपि दुर्गमे। शिववामाङ्कनिलया कामराजाधिदेवता। सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्री ललिते प्रेमरूपिणी। दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी। सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे। त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा। गूढशत्रुन्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः। सर्वविघ्नहरं देवी त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं। स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः। द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी। मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः। सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। त्रिपुरे त्वं जगन्माता। श्रीविद्ये परमेश्वरी भक्तानां रक्ष च सर्वेभ्यः सङ्कटादपि दुर्गमे शिववामाङ्कनिलया कामराजाधिदेवता सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्री ललिते प्रेमरूपिणी दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा गूढशत्रुन्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः सर्वविघ्नहरं देवी त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। त्रिपुरे त्वं जगन्माता श्रीविद्ये परमेश्वरी भक्तानां रक्ष च सर्वेभ्यः सङ्कटादपि दुर्गमे शिववामाङ्कनिलया कामराजाधिदेवता सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्री ललिते प्रेमरूपिणी दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा गूढशत्रुन्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः सर्वविघ्नहरं देवी त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। त्रिपुरे त्वं जगन्माता श्रीविद्ये परमेश्वरी भक्तानां रक्ष च सर्वेभ्यः सङ्कटादपि दुर्गमे शिववामाङ्कनिलया कामराजाधिदेवता सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्री ललिते प्रेमरूपिणी दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी। सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे। त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा। गूढशत्रून्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः। सर्वविघ्नहरं देवी त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः। द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी। मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः। सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। त्रिपुरे त्वं जगन्माता श्रीविद्ये परमेश्वरी। भक्तानां रक्ष च सर्वेभ्यः सङ्कटादपि दुर्गमे। शिववामाङ्कनिलया कामराजाधिदेवता। सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्री ललिते प्रेमरूपिणी। दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी। सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे। त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा। गूढशत्रून्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः। सर्वविघ्नहरं देवी त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः। द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी। मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः। सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। त्रिपुरे त्वं जगन्माता श्रीविद्ये परमेश्वरी। भक्तानां रक्ष च सर्वेभ्यः सङ्कटादपि दुर्गमे। शिववामाङ्कनिलया कामराजाधिदेवता। सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्री ललिते प्रेमरूपिणी। दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी। सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे। त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा। गूढशत्रून्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः। सर्वविघ्नहरं देवी। त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। त्रिपुरे त्वं जगन्माता श्रीविद्ये परमेश्वरी भक्तानां रक्ष च सर्वेभ्यः सङ्कटादपि दुर्गमे। शिववामाङ्कनिलया कामराजाधिदेवता सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्री ललिते प्रेमरूपिणी दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे। त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा। गूढशत्रुन्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः सर्वविघ्नहरं देवी त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। त्रिपुरे त्वं जगन्माता श्रीविद्ये परमेश्वरी भक्तानां रक्ष च सर्वेभ्यः सङ्कटादपि दुर्गमे। शिववामाङ्कनिलया कामराजाधिदेवता सर्वशक्तिस्वरूपा त्वं रक्ष मां दुर्जनेभ्यतः। चिन्मात्रा त्वं जगद्धात्री ललिते प्रेमरूपिणी दारिद्र्यदुःखनाशिन्यै नमो रक्षस्व मां सदा। त्रिकोणपीठवासिन्यै मन्त्रराजस्वरूपिणी सर्वसिद्धिप्रदायिन्यै रक्ष मां देवि दुष्कृते। राज्यं पुत्रं धनं सौख्यं यशः कीर्तिमुपैहि मे। त्वत्कवचं पठिष्यामि त्रिपुरे रक्ष मां सदा। विद्यां बुद्धिं च मे देहि कार्यसिद्धिं च सर्वदा। गूढशत्रुन्नाशय त्वं त्रिपुरे पाहि मां सदा। क्लेशरहितजीवनं स्यान्मम त्वत्प्रसादतः सर्वविघ्नहरं देवी त्वत्प्रदं शरणं मम। षोडशाक्षरयुक्तं यः पठे स्तोत्रमिदं शुभं स सप्तजन्मकृतं पापं हन्ति त्वं कृपया शिवे। स्नानकाले जपन् भक्त्या नक्तं वा नियमस्थितः द्रष्टव्यं सिद्धिदं स्तोत्रं त्रिपुरा त्वं प्रसन्नता। रक्षणाय महादेवी त्रैलोक्यत्राणकारिणी मम दुर्गाणि छिन्द्याशु त्वं च रक्षाशु सर्वथा। इदं स्तोत्रं त्रिपुराया रक्षायै यः पठेन्नरः सर्वत्र जयमाप्नोति भवत्येव शुभं शनैः। श्री त्रिपुरसुन्दरी रक्षा स्तोत्रं श्री त्रिपुरसुन्दरी देव्यार्पणमस्तु।